अथ एको नाशीतितमः सर्गः निर्गतं मकराक्षं ते दृष्ट्वा वानरपुङ्गवाः आप्लुत्य सहसा सर्वे योद्धुकामा व्यवस्थिताः ततः प्रवृत्तं सुमहत् तद्युद्धं लोमहर्षणं निशाचरैः प्लवङ्गानाम् देवानां दानवैरिव वृक्षशूलनिपातैश्च गदापरिघपातनैः अन्योन्यं मर्दयन्ति स्म तदा कपिनिशाचराः शक्तिखड्ग गदाकुन्तैस्तोमरैश्च निशाचराः पट्टिशैर्भिन्दिपालैश्च बाणपातैः समन्ततः पाशमुद्गरदण्डैश्च निर्घातैश्चापरैस्तथा कदनं कपिसिंहानां चक्रुस्ते रजनीचराः बाणौघैरर्दिताश्चापि खरपुत्रेण वानराः सम्भ्रान्तमनसः सर्वे दुद्रुवुर्भयपीडिताः तान् दृष्ट्वा राक्षसाः सर्वे द्रवमाणान् वनौकसः नेदुस्ते सिंहवद्दृप्ता राक्षसा जितकाशिनः बिद्रवत्सु तदा तेषु वानरेषु समन्ततः रामस्तान् वारयामास शरवर्षेण राक्षसान् वारितान् राक्षसान् दृष्ट्वा मकराक्षो निशाचरः कोपानलसमाविष्टो वचनं चेदमब्रवीत् तिष्ठ राम मया सार्धं द्वन्द्वयुद्धं भविष्यति त्याजयिष्यामि ते प्राणान् धनुर्मुक्तैः शितैः शरैः यत्तदा दण्डकारण्ये पितरं हतवान् मम तदग्रतः स्वकर्मस्थं स्मृत्वा रोषोऽभिवर्धते दह्यन्ते भृशमङ्गानि दुरात्मन् मम राघव यन्मयासि न दृष्टस्त्वम् कस्मिन् काले महावने दिष्ट्यासि दर्शनं राम मम त्वं प्राप्तवानिह काङ्क्षितोऽसि क्षुदार्तस्य सिंहस्येवेतरो मृगः अद्य मद्बाणवेगेन प्रेतराड्विषयं गतः ये त्वया निहताः शूराः सहतैश्च वशिष्यसि बहुनात्र किमुक्तेन शृणु राम वचो मम पश्यन्तु सकला लोकास्त्वां मां चैव रणाजिरे अस्त्रैर्वा गदया वापि बाहुभ्यां वारणाजिरे अभ्यस्तं येन वा राम वर्ततां तेन वा मृधम् मकराक्षवच श्रुत्वा रामो दशरथात्मजः अब्रवीत् प्रहसन् वाक्यमुत्तरोत्तरवादिनम् कथसे किं वृथा रक्षो बहून्यसदृशानि ते नरणे शक्यते जेतुम् विना युद्धेन वाग्बलात् चतुर्दशसहस्राणि रक्षसां त्वत्पिता च यः ऋषिराधूषणश्चापि दण्डके निहतो मया स्वाशिताश्चापि मांसेन गृध्रगोमायुवायसाः भविष्यन्त्यद्य वै पाप तीक्ष्णतुण्डनखाङ्कुशाः राघवेणैव मुक्तस्तु मकराक्षो महाबलः बाणौघानमुचत् तस्मै
राघवायरणाजिरे ताञ्छराञ्छरवर्षेण रामश्चिच्छेदनैकदा ताञ्छराञ्छरवर्षेण रामश्चिच्छेदनैकदा निपेतुर्भुवि विच्छिन्ना रुक्मपुङ्खाः सहस्रशः तद्युद्धमभवत्तत्र समेत्यान्योन्यमोजसा हरराक्षसपुत्रस्य सूनोर्दशरथस्य च जीमूतयोरिवाकाशे शब्दो जातलयोरिव धनुर्मुक्तः स्वनोऽन्योन्यम् श्रूयते चरणाजिरे देवदानवगन्धर्वाः किन्नराश्च महोरगाः अन्तरिक्षगताः सर्वे द्रष्टुकामास्तमद्भुतम् विद्धमन्योन्यगात्रेषु द्विगुणम् वर्धते बलम् कृतप्रतिकृतान्योन्यम् कुरुतान्तौरणाजिरे राममुक्तांस्तु बाणौघान् राक्षसस्त्वच्छिनद्रणे रक्षो मुक्तांस्तु रामो वै नैकधा प्राच्छिनच्छरैः बाणौघविततः सर्वा दिशश्च प्रदिशस्तथा सञ्छन्ना वसुधा चैव समन्तान्न प्रकाशते ततः क्रुद्धो महाबाहुर्धनुश्चिच्छेदसंयुगे अष्टाभिरथनाराजैः सूतं बिव्याधराघवः भित्त्वा रथं शरैरामो हत्वा अश्वानपातयत् विरथो वसुधास्थस्स मकराक्षो निशाचरः तत्तिष्ठद्वसुधां रक्षः शूलं जग्राह पाणिना त्रासनं सर्वभूतानां युगान्ताग्निसमप्रभम् दुरवापं महच्छूलं रुद्रदत्तं भयङ्करं जाज्वल्यमानमाकाशे सङ्घारास्त्रमिवापरम् यं दृष्ट्वा देवताः सर्वा भयार्ता विद्रुता दिशः बिभ्राम्य च महच्छूलं प्रज्वलन्तं निशाचरः सक्रोधात् प्राहिणोत्तस्मै राघवाय महाहवे तमापतन्तं ज्वलितं खरपुत्रकराच्युतम् बाणैश्चतुर्भिराकाशे शूलं चिच्छेदराघव सभिन्नो नैकधा शूलो दिव्यहाटकमण्डितः जशीर्यतमहोल्केव रामबाणार्दितो भुवि तच्छूलं निहतं दृष्ट्वा रामेणाक्लिष्टकर्मणा साधु साध्वितिभूतानि व्याहरन्ति नभो गताः तं दृष्ट्वा निहतं शूलं मकराक्षो निशाचरः मुष्टिमुद्यम्य काकुत्स्थं तिष्ठ तिष्ठेति चाब्रवीत् स तं दृष्ट्वा पतन्तं तु प्रहस्य रघुनन्दनः पावकास्त्रं ततो रामः सन्दधे तु शरासने तेनास्त्रेण हतं रक्षः काकुत्स्थेन तदारणे सञ्छिन्नहृदयं तत्र पपात च ममार च दृष्ट्वा ते राक्षसाः सर्वे मकराक्षस्य पातनम् लङ्कामेव प्रधावन्त रामबाणभयार्दिताः दशरथनृपसूनुबाणवेगै रजनिचरं निहतं
శంఖరాత్మజం తం ప్రదదిషు రథ దేవతాః ప్రహృష్టాః గిరిమివ వజ్రహతం యథా వికీర్ణం. ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకియే ఆదికావ్యే యుద్ధకాండే ఏకోనాశీతితమః సర్గః.